भक्त्या देवं प्रगच्छामि देवाय परमात्मने राहिमान्नरकाघोरा दिव्यघोतिर्नमोऽस्तुते ज्योतिष्पदेन पाशाधयामि ज्योतिर्पदं पाशाधयामि भास्पदेन पाशाधयामि रोचमालां पाशाधयामि मल्मला भवन्तीं पाशाधयामि दीपज्योतिर्देवताय नमः दीपज्योतिर्देवताय नमः हरि ओम् देवदेवाय नमः प्रार्थना पूर्वक नमस्कारं समर्पयामि अपवित्रः पवित्रो वा सर्वावस्थां करोतु वा यत्परे पुण्डरीकाक्षो सबाह्याभ्यन्तरस्तुतिः गोविन्देन सदा स्नानो गोविन्देन सदा जपो गोविन्देन सदा ध्यानो सदा श्रीगोविन्दकीर्तनो आजन्याः श्रीमठलि हस्तं प्रक्षाल्य केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा मళ్ళీ చేయి శుభ్రం చేసుకో గోవిందాయ నమః విష్ణవే నమః మధుసూదనాయ నమః త్రివిక్రమాయ నమః వామనాయ నమః శ్రీనాయ నమః ఋషికేశాయ నమః పద్మనాభాయ నమః దామోదరాయ నమః సంకర్షణాయ నమః వాసుదేవాయ నమః ప్రద్యుమ్నాయ నమః నిరుద్ధాయ నమః పురుషోత్తమాయ నమః దోక్షదాయ నమః నారసింహాయ నమః అచ్యుతాయ నమః జనార్దనాయ నమః ఉపేంద్రాయ నమః హరయే నమః శ్రీకృష్ణాయ నమః శ్రీకృష్ణపరబ్రహ్మణే నమో నమః यशिवरामरूपाभ्यां या देवी सर्वमङ्गलाम् अक्षरपूज्येन यशिवरामरूपाभ्यां या देवी सर्वमङ्गलाम् तया संस्मरणात् पुंसां सर्वतो जगमङ्गलो वापस्तेषां जगस्तेषां कुतस्तेषां पराभवः येषामिन्दूवरस्यानो हृदयस्थो जनार्दनः आपदामपहर्तारो दातारो सर्वसम्भवान् लोकाभिरामं श्रीरामं भूया भूयो नमाम्यः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायण नमोऽस्तुते पूर्वयेंदु लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणी हिरण्यगर्भाभ्यां नमः सचीपुरन्दराभ्यां नमः अरुन्धती वसिष्ठाभ्यां नमः श्री सीतारामाभ्यां नमः सर्वेभ्यो महागणेभ्यो ब्राह्मणेभ्यो वेदविद्या नमो नमः अयं मुहूर्तस्य मुहूर्तस्तु प्राणानायम्य अक्षतल फलकद्वं वनक्कि वेयंడి उत्तिष्ठन्तो भूतपिशाचाः एते भूमिभारकाः एतेषाम् विरोधेन ब्रह्मकल्पसमारभे ओं भूः ओं भुवः ओं सुवः ओं महः ओं जनः ओं तपः ओं सत्यं ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्